सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। भारतीयबालिका काचित् विवाहानन्तरं चीनदेशं गतवती। तस्मिन् समये जपानदेशस्य प्रभावेण बहवः देशाः भयभीताः आसन्। तेषु चीनदेशः अपि अन्यतमः। युद्धभीत्या पुत्री भारतं प्रत्यागता। तस्याः माता नितान्तं भक्तिमती आसीत्। माता सर्वदा कथयति स्म, भगवति श्रद्धावान् कश्चन यदि सङ्कटकाले श्रद्धया भगवन्तं प्रार्थयेत तर्हि भगवान् तदीयां प्रार्थनाम् अवश्यं शृणुयात्। तत् स्मरन्ती पुत्री भयेन मातरम् उक्तवती, जपानदेशेन यदि युद्धं क्रियेत तर्हि चीनसहिताः नैके देशाः उद्वस्थाः भवेयुः। मातः, भवत्याः तु ईश्वरे पूर्णश्रद्धा अस्ति। भवती ईश्वरं प्रार्थयेत् चेत् एतस्मात् सङ्कटात् बहूनां रक्षणं भवितुम् अर्हेत इति। तादृशीं कां प्रार्थनां कुर्याम् इति भवती अभिप्रैति? माता पृष्टवती। पुत्री उक्तवती, मातः, जपानदेशे महान् भूकम्पः भवेत्, येन समग्र जपान् देशः एव नष्टः भवेत् इति भगवन्तं प्रार्थयताम्। एतत् श्रुत्वा आश्चर्यान्विता माता उक्तवती, पुत्री, कस्यापि प्रार्थनां श्रुत्वा कामपि आपदं सृष्ट्वा असङ्ख्यानां निर्दुष्टजनानां मारणार्थं तत्परः भवितुं किम् ईश्वरः तावान् क्रूरः भवेत्? कस्यापि देशस्य अधिकांशप्रजाः भवन्ति शान्तिप्रियाः। तासां मनसि युद्धं, नरसंहारः इत्यादीनि चिन्तनानि अपि न उद्भवन्ति। कस्यापि अहितम् अपि ते जनाः न कामयन्ते कदाचित्। तथापि जपानदेशस्य अनिष्टं कामयामाना भवती स्वहृदयं किमर्थं कलुषितं करोति? एतत् न योग्यं खलु? कस्यचन राष्ट्रनायकस्य अविवेकेन जायमानः नरसंहारः अपि मा भवतु इति अस्माभिः चिन्तनीयम्। सर्वेषां हितम् एव कामयतां पुत्री इति। मातुः हृदयवैशाल्यम् अवगत्य पुत्री लज्जिता अभवत्। स्वीयं चिन्तनं स्वार्थपरम् इति अवगत्य जपानं प्रति घृणाभावं त्यक्तवती सा नूतनं विवेकं प्राप्य मातरं क्षमाम् अयाचत्।